व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके ऋषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य जीवति तु वंशे युवा इति सूत्रात् व्याख्यानम् आरभ्यते। एतस्य सूत्रस्य विषये काशिका ग्रन्थे अत्र विचारः भवति। अत्र वंशपदार्थः कः इति विषये काशिकाकारः व्याख्याति। तत्र पूर्वं वंशः कः, वंश इति पदेन कस्य ग्रहणं भवति? अभिजन प्रबन्धः वंशः इति वंशपदार्थः भवति। अभिजन प्रबन्धः इत्यस्य तात्पर्यं किं भवति? अभिजनाः पित्रादयः। कथं ते अभिजनाः भवन्ति? अभिजायन्ते येभ्यः पुत्रादयः इति अभिजनाः। अभिजन पदार्थः भवति। अभिजायन्ते पित्रादयः येभ्यः ते अभिजायन्ते येभ्यः पुत्रादयः ते अभिजनाः। अभिजनानां प्रबन्धः इति अभिजन प्रबन्धः। प्रबन्धः नाम सन्तानः। अनेन अभिजन प्रबन्धः नाम वंशः अनेन ज्ञायते। अभिजन शब्दस्य अर्थः भवति अत्र पित्रादयः, प्रबन्धः इति शब्दस्य सन्तानः, अभिजन प्रबन्धः इत्यस्य वंशः, वंशपरम्परा इत्युक्ते। तत्र भवः वंशः पित्रादिः इति वंशपदार्थः। तस्मिन् जीवति सति पौत्रप्रभृति अपत्यं युवसंज्ञं भवति। तस्मिन् जीवति, जीवति वंशे युवा इति। गोत्रसंज्ञा विधायकं सूत्रम् आसीत् अपत्यं पौत्रप्रभृति गोत्रम्। युवसंज्ञा विधायकं सूत्रं वर्तते जीवतु वंशे युवः। तो वंशे पित्रादि, आदि इत्युक्ते पितामहः, प्रपितामहः से आदि ग्रहणं भवति। तो पित्रादयः पितृपितामहः प्रपितामहादयः। पितामहस्य पौत्रः गोत्रापत्यं भवति, किन्तु प्रपितामहस्य प्रपौत्रः यः भवति स युवापत्यं भवति। वृद्धप्रपितामहस्यापि यः तत्र वर्तते प्रपौत्रः सोऽपि युवापत्यं वर्तते। एवं रूपेण एतेषां समेषां युवसंज्ञा भवति। किन्तु अत्र एकः अत्र नियमः भवति यत् प्रपौत्रात् आरभ्य तत्र प्रपितामह पर्यन्तं सर्वेपि जनाः जीविताः स्युः। प्रपितामहोऽपि जीवति, पितामहोऽपि जीवति, पितापि जीवति, तर्हि प्रपौत्रः युवसंज्ञकः भवति। एवं वृद्धप्रपितामहः इत्यस्यापि जीवति सति सः तत्र युवसंज्ञकः एव भवति। मृते तु अत्र गोत्रापत्यमेव भवति इति अयं नियमः।
पौत्र प्रभृति च न सामान्य अधिकरण अपत्यम विशेषस्य किम तर्हि षष्ठ्या विपरिणम्यते पौत्र प्रभृति यत् अपत्यम पौत्र प्रभृति यत् अपत्यम तत् गोत्र संज्ञकम तेन चतुर्थादर्भि युव संज्ञा विधीयते प्रयोगात्र गार्ग्याणः वात्स्यायनः इति सर्वत्र पूर्ववे कथितः वर्तते अत्र तु इति कथितं वर्तते जीवति तु वंशे इत्यत्र जीवति यत्र तु इति कथं तु इति शब्दस्य किं तात्पर्यं वर्तते काशिकाकारः वदति तु शब्दः अवधारणार्थः युव संज्ञैव भवति न गोत्र संज्ञा इति एतस्य तात्पर्यम् एवं रीत्या एतस्य व्याख्यानं काशिकाकारेण अत्र विहितम् अत्र भाष्यकारः किं वदति तावत् विचारयामः भाष्यकारः कथयति जीवति तु वंशे युवेति पौत्र प्रभृत्यपेक्षम् पौत्र प्रभृत्यपेक्षं जीवति तु वंशे युवा इति कथनम् अर्थात् जीवति तु वंशे युव इति पौत्र प्रभृत्यपेक्षं चेति अर्थात् पौत्रम् अतिरिच्य पिता पितामहः प्रपितामहः एते सर्वेपि जीवन्ति चेत् तर्हि तत्र पौत्रः यः वर्तते स युवसंज्ञः भवति इति एतस्य तात्पर्यम् आयाति तत्र प्रश्नः भवति जीवेतु वंशे युवेति पौत्र प्रभृत्यपेक्षं च इत्यभिवक्तव्यं किम् उच्यते तत्र हि वक्तव्यं न वक्तव्यं पौत्र प्रभृतीति वर्तते अपत्यं पौत्र प्रभृति गोत्रम् इत्यस्मात् सूत्रात् अत्र पौत्र प्रभृति इत्यस्य अनुवृत्तिर्भवति तेन जीवति तु वंशे युवा जीवति तु वंशे पौत्र प्रभृति युव संज्ञं भवति एवं रूपेण तत्र निष्पद्यते आता तो एवं तर्हि अन्वाचष्टे पौत्र प्रभृति इति वर्तते किमेतस्य अन्वाख्याने प्रयोजनं यदा अत्र भवान् कथयति यत् पौत्रभृत्यस्य अनुवृत्तिः अत्र भवति तर्हि एतस्य अन्वाख्याने प्रयोजनं किं वर्तते किमर्थम् एतस्य अन्वाख्यानम् अत्र वर्तते अत्र समाधानं वदति भाष्यकारः तच्च दैवदत्यर्थम् दैवदत्ति इति प्रयोगस्य विचारणार्थं वर्तते यथा देवदत्तस्य अपत्यं दैवदत्ति अनन्तरं यदपत्यं तत्र युवसंज्ञामाभूत् एतदर्थम् अत्र पौत्र प्रभृति इत्यस्यापि अनुवृत्तिरत्र क्रियते देवदत्तस्य तर्हि पौत्रे युवसंज्ञा प्राप्नोति एतद् पौत्र प्रभृतिर्भवति उच्यते न पौत्र प्रभृत्यनेन अपत्यम् अभिसंबध्यते पौत्र प्रभृति इति यद अपत्यमिति अतः न पौत्र प्रभृति इति इत्यनेन अपत्यम् अभिसंबध्यते पौत्र प्रभृतिने अपत्यस्य संबंधः न भवति पौत्र प्रभृति इति यद अपत्यम् अर्थात पौत्र प्रभृति यत् अपत्यम् अर्थात पौत्रं विहाय यत् अपत्यं वर्तते अर्थात पितृपितामह प्रपितामह आदीनाम् एतेषां ग्रहणं भवति तर्हि पौत्रं यद् वर्तते यत् प्रपितामहस्य प्रपौत्रः भवति तस्य युवसंज्ञा भवति अतएव अत्र उच्यते किं तर्हि वंशः अभिसंबध्यते पौत्र प्रभृति वंशे जीवति यत् अपत्यं पौत्र प्रभृति वंशे जीवति यद अपत्यं प्रपौत्रं वर्तते तस्य युवसंज्ञा भवति एवमपि देवदत्तस्य द्वौ पुत्रौ तयोः कनीयस्य युवसंज्ञा प्राप्नोति भ्रातरि च ज्यायसि इत्यत्र एवमपि देवदत्तस्य यदा द्वौ पुत्रौ भवतः तयोः कनीयसि स्थिते यः ज्येष्ठः पुत्रः भवति तस्य युवसंज्ञा भवति भ्रातरि च ज्यायसि इति सूत्रेण तस्य युवसंज्ञा भवति एवं तर्हि अपत्यम एव अभिसंबध्यते न तु पौत्र प्रभृति सामानाधिकरण अपत्यम अत्र अपत्यम एव संबध्यते न तु पौत्र प्रभृति सामानाधिकरण्यम अपत्यम भवति नैवं विज्ञाते पौत्र प्रभृति यद अपत्यम
इति न गीयते। अत्र पौत्र प्रभृति इति अपत्यस्य विशेषणं रूपं नास्ति। तर्हि किं स्वरूपं तस्य वर्तते? पौत्र प्रभृतेः यद् अपत्यं, पौत्र प्रभृतेः यद् अपत्यं वर्तते तस्य युवसंज्ञा भवति। अतएव अत्र व्याख्याता प्रदीपः कथयति एतच्च इहार्थात् अपत्यग्रहणात् लभ्यते। अर्थात यद् अपत्यं वर्तते ततः पूर्वं यत् पौत्र प्रभृति वर्तते, अर्थात पितामहः प्रपितामहः प्रपितामहः पितामहः पिता इति भवति। तो अपत्येक्षा पौत्र प्रभृति इति पितामहः पिता पौत्रः। तो एतेषु जीवितेषु अर्थात पितामहोऽपि जीवति, पितापि जीवति, पौत्रः अपि जीवति। तदा यद् अपत्यं वर्तते तस्य युवसंज्ञा भवति इति तात्पर्यं वर्तते। वृद्धस्य च पूजायां, वृद्धस्य पूजायां युवसंज्ञा वक्तव्या। वृद्धस्य, यः वृद्धः वर्तते, ज्ञानवृद्धः वयोवृद्धः, तस्य सम्मान विषयेपि युवसंज्ञा भवति वृद्धस्य पूजायाम् इति एतद्वार्तिकं कथयति। वृद्धस्य पूजायां युवसंज्ञा वक्तव्या। तत्र भवन्तो गार्ग्यायणाः तत्र भवन्तो वात्स्यानाः। एवम् अत्र व्यवस्था काचन विद्यते। तत्र प्रश्नः भवति किं पुनरिह पूजा, अत्र पूजा कीदृशी, किं रूपा पूजा अत्र वर्तते? उच्यते युवत्वं लोके ईप्सितं पूजा इत्युपचर्यते। लोके युवत्वं ईप्सितं, युवत्वं ईप्सितं तर्हि पूजा इत्युपचर्यते। तस्य पूजा इति व्यवहारः भवति। तत्र भवन्तश्च पूज्यत्वेन उपचर्यमाणाः पूजिताः भवन्ति। तत्र भवन्तः युवत्वेन उपचर्यमाणाः, युवत्वेन उपचर्यमाणाः व्यवहार्यमाणाः पूजिताः भवन्ति, सम्मानिताः भवन्ति। एवं रूपेण अत्र स्वरूपमस्य वर्तते। अत्र या युवसंज्ञा सा स्वार्थे वर्तते। अत्र कश्चन तस्य तादृशः अर्थः पारिभाषिकः अत्र न गृह्यते इत्यर्थः। अतएव अत्र पूजार्थं वर्तते, उपचर्यार्थं वर्तते, सम्मानार्थं वर्तते। अत्र कैयटः किञ्चित् एतस्य विषये समादधाति। सः कथयति ननु युवशब्दः अनपेक्षितप्रवृत्तिनिमित्तः एव संज्ञा इति कथम् एतत् उच्यते? प्रायेण अल्पवयसः जीवद्वंश्यत्वं संभवति इति तद् अध्यारोपः पूजा इति। एक अनेक रूपेण पूजा पदार्थः अत्र कथितः। अध्यारोप अर्थात आरोपित युवत्वं तत्र वर्तते, साक्षात् युवत्वं तत्र नास्ति इति पूजा पदार्थः अत्र गृहीतः वर्तते। अग्रे तावद् वार्तिकारः वदति अपत्यो वा गोत्रम्, आपत्यो वा गोत्रम् अथवा आपत्यः गोत्रसंज्ञः भवति इति वक्तव्यम्। आपत्यः अत्र किमस्ति? आपत्यः इति गोत्रसंज्ञा भवति इति वक्तव्यम्। इत्यते अत्र परमप्रकृतेश्चापत्यः, परमप्रकृतेः च अपत्यः भवति इति वक्तव्यम्। परमप्रकृतेः अर्थात् या मुख्या प्रकृतिः भवति तस्मात् अनन्तरापत्ये एव अत्र प्रत्ययः पूर्वं भवति। तो परमप्रकृतेश्च अपत्यो भवति इति वक्तव्यम्। आपत्या जीवत वंश्या स्वार्थे द्वितीयः युवसंज्ञः इति अपरं वार्तिकं भवति। आपत्या जीवद्वंश्यात्, आपत्या जीवद्वंश्यात् स्वार्थे द्वितीयः प्रत्ययः भवति स च युवसंज्ञो भवति इति वक्तव्यम्। तो आप जीवद्वंश्यात् युवा आपत्या अर्थात एवं भूतं यद अपत्यं यस्मात् तत्र
पितृपर्यन्तं त्रयः वंशाः जीविताः सन्ति तत्र अपत्यस्य अत्र युवसंज्ञा भवति अपत्या जीवद्वंशः स्वार्थे द्वितीयः प्रत्ययः स च युव स्वार्थे यः द्वितीयः प्रत्ययः सः युवसंज्ञः भवति इति वक्तव्यम् स च अस्त्रियाम् अर्थात् स च स्त्रियां न भवति इत्यर्थः अस्त्रियां भवति अर्थात् पुल्लिङ्गे नपुंसकलिङ्गे न भवति अग्रे तावत् वार्तिकं भवति एको गोत्रग्रहणानार्थक्यं च एवं च कृत्वा एकः गोत्रग्रहणम् अनर्थम् एको गोत्र इत्यत्र एकः गोत्रग्रहणम् अत्र अनर्थकं भवति अग्रे तावत् वार्तिकं भवति तत्र बहुवचनलोपिषु च सिद्धम् यतोहि बहुवचन विषये गोत्र प्रत्ययस्य अत्र लुक् कथितः वर्तते एवं तत्र विचारः तादृशः समागतः यतोहि तत्र तथा लुक् कथितः भवति यदा तत्र सूत्रं वर्तते तच्च सूत्रमस्ति कथयामि तावत् यायायोश्च इति सूत्रं वर्तते एतत् सूत्रं गोत्रे यत् ययन्तम् अयन्तं वा तद् अवयवयोः एतयोः यय अय इत्यनयोः लुक् स्यात् तत्कृते बहुत्वे न तु स्त्रियाम् एवं रूपेण अत्र सूत्रं वर्तते यययोश्च इति सूत्रं तत्सूत्रम् अत्र बहुत्वे लोपं विदधाति स्त्री विषये लोपं विदधाति अत्र बहुवचन लोपि सिद्धं भवति तत्र विदानाम् अपत्यं माणवकः इति विगृह्य विद शब्दात् द्वेकयोः उत्पत्तिर्भवति अय प्रत्ययस्य तेन वैदः वैदौ इति भवति किन्तु बहुत्व विवक्षायाम् अत्र लुक् भवति अयोषि सूत्रेण अय प्रत्ययस्य तेन विदाः इत्येव भवति अतएव अत्र वैदस्य अपत्यानि बहवः माणवकाः इति विग्रहे विद शब्दात् बहुत्व विवक्षायाम् अत्र यः अय प्रत्ययः तस्य ययोश्च इति सूत्रेण लुकि सति बहुत्वविवक्षायां विदाः इत्येव सिद्ध्यति एवं रूपेण एतस्य सूत्रस्य व्याख्यानं जीवद्वंशे वा युवा इति सूत्रस्य अत्र भाष्यग्रन्थे लिखितं वर्तते अग्रे तावत् सूत्रं भवति तत्र वान्यस्मिन् सपिण्डे स्थविरतरे जीवति अत्र सपिण्ड इति पदार्थः कः इति विषये काशिकाकारः वदति सप्तपुरुषावधयः सपिण्डाः स्मर्यन्ते सप्तपुरुषावधयः अर्थात् यः साम्प्रतं पुत्रः वर्तते ततः पूर्वं ये सप्तपुरुषाः सन्ति ते सर्वे सपिण्डाः उच्यन्ते आत्मनः प्रभृति पित्रादिषु पुत्रादिषु वा गण्यमानेषु सप्तमः पुरुषः येषां ते तथोक्ताः अत्र सर्वेपि अत्र सपिण्ड पदार्थाः अर्थात् सपिण्ड पदेन ग्राह्याः भवन्ति तेषां ग्रहणम् अत्र भवति येषाम् उभयत्र दशाहानि कुलस्य अन्नं न भुञ्जते येषाम् उभयत्र दशाहानि उभयत्र नाम तत्र मृतसूतके जातकसूतके वा मृतकसूतके जातकसूतके वा दशाहानि कुलस्य अन्नं न कश्चन भुङ्क्ते एवं इत्येवम् अधिकायां क्रियायां तेषाम् अनधिकारः भवति
भ्रातुः अन्यस्मिन् सपिण्डे स्थविरे जीवति पौत्र प्रभृतेः अपत्यं जीवदेव युवसंज्ञं वा भवति। भ्रातुः अन्यस्मिन् सपिण्डे स्थविरे जीवति, अन्यस्मिन् सपिण्डे स्थविरे जीवति पौत्र प्रभृतेः अपत्यं जीवदेव युवसंज्ञं विकल्पेन प्राप्नोति। प्रकृतं जीवित ग्रहणं सपिण्डस्य विशेषणं वर्तते। अर्थात वान्यस्मिन् सपिण्डे स्थविरे जीवति इति जीवति इति शब्दः जीवति सपिण्डे इति तस्य तात्पर्यम्। अत्र जीवति शब्दः सपिण्डस्य विशेषणं वर्तते। प्रकृतं जीवति ग्रहणं सपिण्डस्य विशेषणम्। इदं तु संज्ञिनः। अत्र तरभ निर्देशः स्थविर तरे इति लिखितं वर्तते। तर्हि उभयोः उत्कर्षार्थः। उत्कर्ष उत्कर्षतरस्मात्। तर्हि उत्कृष्टता कथं भवति? स्थानेन वयसा च उत्कृष्टे। स्थानेन स्यात् वयसा वा उत्कृष्टः स्यात्। स्थानेन वयसा च उत्कृष्टे सपिण्डे यथा स्यात्। यथा पितृव्ये पितामहे भ्रातरि च वयसाधिके जीवति इति सपिण्डे इत्यत्र तात्पर्यम्। पितृव्ये जीवति, पितामहे जीवति, भ्रातरि च जीवति, वयसाधिके जीवति, तदा तत्र जीवसंज्ञा तस्य भवति। गर्गस्य अपत्यं गार्ग्यायणः गार्ग्यो वा, तत्र कार्यद्वयं भवति। वात्स्यायनः वात्स्यो वा, दाक्षायणः दाक्षिर्वा, वात्स्यायनः वात्स्यो वा एकत्र अत्र युवापत्य विषये ययो क्षेत्रेण फक् प्रत्ययः। अन्यथा वर्गादिभ्यो यैति यस्य खाली केवलं वात्स्यः इति रूपम्। एवं दाक्षायणः दाक्षिः। यदा यं क्षेत्रेण फक् भवति तदा दाक्षायणः, यदा न भवति तर्हि अति इति ई कृते दाक्षिः इत्येव सिद्ध्यति। स्थविरे इति किम्? अत्र स्थविर इति शब्दः कथं वर्तते? स्थानवयो न्यूने गार्ग्यो एव। स्थानात् न्यूनः, वयसः न्यूनः। अत्र गर्गादिभ्यो इति गोत्रे अत्र गार्ग्यः एव भवति। जीवति इति किम्? मृते मृतो वा गार्ग्यः एव भवति। सपिण्डे जीवति, सपिण्डे मृते, अथवा स्वयं यः अपत्यः सः मृतः। अपत्यं यः सः मृतः चेत् तर्हि तस्य कृते गार्ग्यः इति प्रयोगः भवति, गार्ग्याणः इति प्रयोगः न भवति। एवं रूपेण काशिकाग्रन्थे अत्र वान्यस्मिन् सपिण्डे स्थविरे जीवति इति सूत्रस्य व्याख्यानं भवति। भाष्यकारः अत्र वैशद्येन व्याख्याति एतत् सूत्रम्। सः कथयति पूर्वं यत् अत्र वान्यस्मिन् इत्यत्र अन्यस्मिन् इत्यत्र अन्यग्रहणं किमर्थं? पूर्वं प्रश्नः भवति। उच्यते अत्र सूत्रे पूर्वसमाससूत्रात् भ्रातरि च जायसे इत्यस्मात् भ्रातरि इत्यस्य अनुवृत्तिर्भवति। तत्र सपिण्ड मात्रे तस्य सम्बन्धः स्यात्। एतदर्थम् अत्र अन्यग्रहणं वर्तते। अथ स्थविरतर ग्रहणं किमर्थम्? वान्यस्मिन् सपिण्डे स्थविरतरे जीवति। स्थविरतरे इति इत्यस्य किं तात्पर्यं वर्तते? उच्यते उभयतोः विशिष्टे यथा उभयतानां स्थानतः यस्य वैशिष्ट्यं भवति, वयसः वा यस्य अवशिष्ट तत्र विशिष्टं भवति, तत्रापि स्यात्। एतदर्थम् अत्र स्थविरतरे इति ग्रहणं वर्तते। अथ जीवतीति वर्तमाने पुनः जीवित ग्रहणं किमर्थम्? अत्र जीवति द्विवंशे युवा इत्यस्मात् सूत्रात् जीवति इत्यस्य अनुवृत्तिरत्र स्यात्। पुनः वान्यस्मिन् स्थविरतरे जीवति, वान्यस्मिन् सपिण्डे स्थविरे जीवति, तत्र जीवति इत्यस्य ग्रहणं किमर्थं कृतं वर्तते इति प्रश्नः। अत्र भाष्यकारः समाददाति जीवतः जीवति यथा स्यात् मृते मा भूत्। मृते हि गार्ग्यो मृतः इत्येव भवितव्यम्। जीवतः जीवति
जीवतः जीवतित्यस्य जीवति इत्याख्यान पदम संग विशेषणार्थम ये कथितम वर्तते। अर्थात ये तत्र ये सन्ति पौत्र प्रभृतयः ते सर्वे यदा जीवन्तः एव भवन्ति तदा यत् अपत्यम तस्य युव संज्ञा भवति इत्यर्थः। इति जीवत् इत्यस्य तात्पर्यम् अत्र वर्तते। चेन् मृतः भवति सः यः अपत्यं वर्तते सः मृतः भवति चेत् तर्हि केवलं तत्र गार्ग्यः इति प्रयोगः भवति। मृतः गार्ग्यः एव रूपः। अग्रे तावत् अत्र भाष्यकारः वदति यत् अथ गोत्रयूनोः समावेशो भवति ताहो न। अत्र एक संज्ञाधिकारात् यतो योग गोत्रे एकं सूत्रं नियम सूत्रं वर्तते तत्र गोत्रे एकस्य एकैव संज्ञा भवति इति रीत्या अत्र गोत्रयूनोः समावेशः भवति अथवा न भवति इति प्रश्नः अत्र भवति। अत्र प्रश्नस्य उपरि प्रश्नः किञ्च प्राप्नोति यदा न भवति तर्हि किं स्यात् उच्यते बाढं प्राप्नोति। चेत् अत्र गोत्रयोनोः समावेशः न भवति तर्हि किं प्राप्नोति बाढं प्राप्नोति। न हि अयम् एक संज्ञाधिकारः। अत्र एक संज्ञाधिकारः नास्ति। अर्थात एकस्यैव गोत्र संज्ञा युव संज्ञा इति भवितुम् अर्हति न। यथा कश्चन प्रपितामहस्य प्रपौत्रः भवति तर्हि स्वपितामहस्य सः पुत्रः भवति। यदा पितामहस्य पुत्रः पौत्रः तर्हि तस्य गोत्र संज्ञा भवति पौत्र प्रभृति गोत्र। एवं प्रपितामहस्य सः प्रपौत्रः तस्य युव संज्ञा स्यात्। एवं रीत्या गोत्रयोनोः समावेशः भवति वा न वा भवति इति प्रश्नः तत्र कः किञ्च प्राप्नोति बाढं प्राप्नोति। न हि अयम् एक संज्ञाधिकारः। अत्र एक संज्ञाधिकारः नास्ति। अतः उभयोः समावेशः एकत्र भवितुम् अर्हति। तो प्रश्नः भवति किञ्च अतः अनेन किम् आयाति किं भवति किञ्च प्राप्नोति। यतो हि अन्यत्र एवं एक संज्ञाधिकारात् अन्यत्र समावेशः प्राप्यते अपि न वा प्राप्यते इति धिया अत्र प्रश्नः जायते। अत्र श्लोकवार्तिकम् अत्र कथितं वर्तते गोत्रयोनोः समावेशे को दोषः तत्कृतं भवेत्। यदा गोत्र संज्ञक युव संज्ञकयोः समावेशः भवति तर्हि कः दोषः तत्कृतं किं भवति तो तत्कृतं प्राप्नोति तत्कृतं भवेत्। अत्र तत्कृतम् अर्थात् युव संज्ञोद्देश्यकं यत् कार्यं तत् प्राप्नुयात् गोत्र संज्ञोद्देश्यं यत् कार्यं तदपि प्राप्नुयात् तत्कृतं प्राप्नोति इत्यस्य तात्पर्यं। गोत्राशयः ये विधेयः ते यून्यपि प्राप्नुवन्ति यदा यास्कानयः लाह्यानयः। अत्र यास्कानयः यास्क शब्दात् अत्र फीय प्रत्ययः स्यात् तेन बहुत्वेक्षाम् आस्कानयः लाह्यानयः इति सेवते। यस्कादिभ्यो गोत्रे अत्र लुक् अपि स्यात् गोत्रत्वात्। यस्कादिषु न दोषोऽस्ति न यूनित्यनुवर्तनात् उच्यते। यस्कादिषु न दोषः किं कारणं न यूनि अनुवर्तनात्। न यूनि इति तत्र अनुवर्तते। कस्मात् अनुवर्तते प्रकृतत्व अनुवर्तते। क्यों प्रकृतं न तौल्यवलिभ्यः इति सूत्रात् अत्र गृह्यते। अग्रे तत्र श्लोकवार्तिकं भवति दोषोत्रिविध पंचाला न यून्यत्यनुवर्तनम्। यदा न यूनि इत्यनुवर्तते तदा
अत्र यः विदाः पञ्चालाः माणवकाः एतेषां सिद्धिः न स्यात्। उच्यते नैष दोषः सम्बन्धम् अनुवर्तिष्यते। अत्र सम्बन्धस्य अनुवर्तनं भवति। न तौल्वलिभ्यः तदराजस्य बहुषु तेनैव अस्त्रियां लुग् भवति। शारीरिकं भिन्ने भवति। तौल्वलिभ्यः यूनि न भवति। यास्कादिभ्यो गोत्र इति सूत्रात् तत्र लुग् भवति, यूनि न भवति। एवं अत्र कार्याणि सन्ति। अर्थात् न तौल्वलिभ्यः अत्र तद्राजस्य बहुषु तेनैव अस्त्रियां लुग् भवति। तौल्वलिभ्यः यूनि न भवति। यस्कादिभ्यो गोत्र इति लुग् भवति, यूनि न भवति। तौल्वलिभ्यः अत्र विवृत्तं भवति। अग्रे ययोश्च अत्र भृगुकुत्स वसिष्ठ गोतमांगिरोभ्यश्च अत्र यः प्रत्ययः तस्य लुग् भवति। यूनि न इत्यस्य अत्र निवृत्तिर्भवति। यथा यूनि न इत्यस्य निषेधः। तर्हि का तर्हि स्वरूपं स्यात्? उच्यते बहुत्ववीक्षायां काण्वायनयस्य छात्राः काण्वायनीयाः अत्र कण्वादिभ्यो गोत्र इति सूत्रेण अत्र अण प्रत्ययः अनन्तरं छ प्रत्यये कृते सति तादृशं स्वरूपं तस्य भवति। अग्रे तावत् उच्यते कण्वादिषु न दोषोऽस्ति न यून्यस्ति ततः परम्। अर्थात् कण्वादिषु कश्चन दोषः नास्ति। किं कारणं? न यून्यस्ति ततः परम्। ततः परं यूनि युवापत्ये तत्र प्रत्ययः न भवति। कण्वादिभ्यो यो विहितः तदन्तात् प्रातिपदिकात् इत्युच्यते। यश्चात्र कण्वादिभ्यः विहितः न तदन्तं प्रातिपदिकम्। यदन्तं च प्रातिपदिकम् असौ तो न असौ कण्वादिभ्यः इत्यनेन गृह्यते। एवं रूपेण अत्र विचारः प्रकटितः ग्रन्थकारेण। अग्रे तावत् उच्यते यत् अत्र इह तर्हि औपगवस्य अपत्यम् औपगविः इति एको गोत्र इति नियमात् अत्र प्रत्ययः न प्राप्नोति। औपगविः इत्यत्र अतः सूत्रणीय प्रत्ययः न स्यात्। या अथवा अत्र ययोश् इति फक् न स्यात्। यन्तातादय एको गोत्रे प्रतिपदम्। प्रतिपदम् अत्र प्रत्ययः विधीयन्ते गोत्राद् यून्यस्त्रियाम् इति। अर्थात् गोत्रवाचकात् यूनि प्रत्ययः भवति अस्त्रियां स्त्रीलिङ्गेन भवति इत्यर्थः। तदन्तात् तर्हि अनेकः प्रत्ययः प्राप्नोति। यदा एको गोत्रे इति नियमः बाध्यते तदा औपगवेः यूनापत्यम् इत्यत्रापि यूनः गोत्रत्वे सति ययोश्च इति फक् प्रसङ्गः भवति। अग्रे तावत् भाष्यकारः कथयति गोत्राद् यूनि च तत् स्मरेत्। गोत्रात् यून्यस्त्रियाम् इति तत् स्मरेत्। अर्थात् गोत्रात् यूनि अस्त्रियां प्रत्ययः प्राप्नोति। किं प्राप्नोति? एकः इत्येव। एकः एव प्रत्ययः प्राप्नोति। द्वितीयः तृतीयः वा न तथा भवति। गोत्रे तर्हि अलुग उक्तः स यून्यपि प्राप्नोति। गोत्रे तर्हि यः अलुग कथितः वर्तते सः यूनि अपि सः अलुग प्राप्तः स्यात्। उच्यते अत्र पुनः अस्तु पुनः यूनि लुक् भवति। यूनि प्रत्यय परे पूर्वस्य लुक् भवति। उच्यते नैवं शक्यम्। एतत् शक्यं नास्ति। कथं शक्यं नास्ति? यतोहि अत्र फक् इति विधाने फीयवावेद विधाने अत्र दोषः स्यात्।
कः दोषः स्यात् शालङ्केः यूनाः छात्राः शालङ्काः पैलस्य पैलीयाः यथा शालङ्केर्यूनाः छात्राः इति विग्रहे अत्र शालङ्क शब्दात् तत्रापि अण् प्रत्यये कृते शालङ्काः इत्येव भवति किन्तु पैलस्य यूनः छात्राः इति विग्रहे अत्र पैलीयाः अत्र छ प्रत्ययः भवति पैलीयः इति भवति भङ्क्योऽन्यतरस्याम् इति अन्यतरस्यां श्रवणं पश्येत् अत्र अन्यतरस्यां श्रवणं कथितं स्यात् तस्माद् युवसंज्ञायां गोत्रसंज्ञायाः प्रतिषेधो वक्तव्यः अतः यत्र युवसंज्ञा वर्तते तत्र गोत्रसंज्ञायाः प्रतिषेधः कथनीयः उभयोः संज्ञायाः समावेशः संज्ञयोः न समावेशः भवितुमर्हति प्रश्नः भवति न वक्तव्यः तुः नियामकः तु अत्र क्रियते स नियामकः भवति तु क्रियते स नियामको भविष्यति जीवति वंशे अपत्यं युवसंज्ञम् एव भवति जीवति तु वंशे युवा यत्र तु इति यत् वर्तते तत्तु ग्रहणम् अत्र किमर्थं वर्तते वंशे यद् अपत्यं युवसंज्ञमेव भवति तु अत्र निश्चयात्मकं भवति कथं तु इति निश्चयात्मकः स्यात् उच्यते निपाताः अनेकार्थाः काः भवन्ति निपातानाम् अनेकार्थत्वात् अत्र तु शब्दस्य अवधारणमर्थः स्वीक्रियते अर्थात् एवार्थे अत्र तु शब्दः भवति अग्रे तत्र विचारं विदधाति भाष्यकारः यदि तर्हि युवसंज्ञायां गोत्रसंज्ञा न भवति स या इष्यते यूनि गोत्राश्रया विधेयस्ते न सिद्ध्यन्ति चेत् अत्र युवसंज्ञायां गोत्रसंज्ञा न भवति तर्हि या इष्यन्ते यूनि गोत्राश्रयाः विधयः तत्र यूनि युवापत्ये गोत्राश्रयाः ये विधयः अर्थात् गोत्र संज्ञाश्रयः ये विधयः अत्र प्राप्ताः भवन्ति तेन सिद्ध्यन्ति यथा गार्ग्याणानां समूहः गार्ग्याणकं दशसमूह इति सूत्रे अत्र प्रत्ययः गार्ग्याणानां किंचित् गार्ग्याणकं गार्ग्याणो भक्तिरस्य इति गार्ग्याणकः अत्र गोत्राश्रयः भूय प्राप्नोति एवं रूपेण अत्र काश्चन आपत्तयः अत्र उपस्थापिताः तत्र भाष्यकारः समाददाति राजन्याद् भूय मनुष्याच्च ज्ञापकं लौकिकं परम् अर्थात् भूय बुधौ यद अयं राज्यस्य मनुष्ययोर्ग्रहणं करोति शास्त्रकारः तद् ज्ञापयति आचार्यः लौकिकं परम गोत्र ग्रहणं लौकिकं परम गोत्र ग्रहणम् अत्र वर्तते युवा च लोके गोत्रमित्युच्यते युवसंज्ञकोऽपि अत्र लोके गोत्रे उच्यते किं गोत्रोऽसि बाणवक गार्ग्यायः इत्युच्यमाने तस्य ग्रहणं भवति किं गोत्रोऽसि बाणवकः वात्स्यायनः अर्थात् वात्स्यायनगोत्रः एवं रीत्या व्याख्यानमस्य भवति अग्रे तावत् विचारः भवति यद्येतच् ज्ञायते औपगवे यूनाः छात्राः औपगवीयाः हीयः गोत्रे इति अण् प्राप्नोति तत्र किं स्यात् उच्यते सामूहिकेषु ज्ञापकं सामूहिकेषु शास्त्रं ज्ञापकं भवति यदि सामूहिषु ज्ञापकं गार्ग्याणानां किञ्चिद् गार्ग्याणकं गार्ग्याणो भक्तियस्य गार्ग्याणकः गोत्राश्रयः भूय न भूय विधौ ज्ञापकम् एवं तत्र विचारः भवति भूय विधान विधौ एतद् ज्ञापकं भवति यदि भूय विधौ ज्ञापकं शालङ्केर्यूनाः छात्राः शालङ्काः इति कथितं भवति भूय विधौ एतद् ज्ञापकं यदि भूय विधौ ज्ञापकं शालङ्केर्यूनाः छात्राः शालङ्काः किमत्र जातं
इयः गोत्रे इत्यण न प्राप्नोति इय प्रत्यांतात् तत्र गोत्रे अण प्रत्ययस्य प्राप्तिः न स्यात् तर्हि किं करणीयम् उच्यते अस्तु तर्हि अविशेषेण भवन्तु प्रत्ययाः तर्हि कथम् औपगवे हि पुनः छात्राः उपगवीयाः अत्र कथं सिद्धिः स्यात् अतः इयो गोत्रे इत्यण प्राप्त अस्तु तर्हि अविशेषेण भाष्यकारे सामान्येन भवतु कथम उपगेयुना छात्र उपगेवीयाः कथम एतेषां तत्र सिद्धिर्भवेत् तदा उच्यते अस्तु तर्हि अविशेषेण कथम यूनश्छात्रः उपगवीयाः इयो इति अण् प्राप्नोति नैष दोषः अत्र दोषः नास्ति गोत्रेणायेयं विशेषयिष्यामः अत्र गोत्रेण आय प्रत्यय इय प्रत्यय अनेन तत्र विशेषणं गोत्रे य इय विहितः एवं रूपेण अत्र तादृशं स्वरूपं भवति इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र जायते अत्र अनन्तरस्य भाष्यस्य अधिकसमयसाध्यत्वात् अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।